श्रीपरशुरामाष्टाविंशतिनामस्तोत्रम्। ऋषिरुवाच यमाहुर्वासुदेवांसं हैहयानां कुलान्तकं त्रिः सप्तकृत्वो य इमां चक्रे निःक्षत्रियां महीं दुष्टं क्षयं भुवो भारमब्रह्मण्यमनीनसत् तस्य नामानि पुण्यानि वच्मि ते पुरुषर्षभ भूभारहरणार्थाय मायामानुषविग्रहः जनार्दनांशसम्भूतः स्थित्युत्पत्त्यप्ययेश्वरः भार्गवो जामदग्न्यश्च पित्राज्ञापरिपालकः मातृप्राणप्रदो धीमान् क्षत्रियान्तकरः प्रभुः रामः परशुहस्तश्च कार्तवीर्यमदापहः रेणुकादुःखशोकघ्नो विशोकः शोकनाशनः नवीननीरदश्यामो रक्तोत्पलविलोचनः घोरो दण्डधरो धीरो ब्रह्मण्यो ब्राह्मणप्रियः तपोधनो महेन्द्रादौ न्यस्तदण्डः प्रणान्तधीः उपगीयमानचरित सिद्धगन्धर्वचारणैः जन्ममृत्युजराव्याधि दुःखशोकभयातिगः इत्यष्टाविंशतिर्नाम्ना मुक्ता स्तोत्रात्मिका शुभा अनया प्रीयतां देवो जामदग्न्यो महेश्वरः नेदं स्तोत्रमशान्ताय नादान्ताय तपस्विने न वेदविदुषे वाच्यमशिष्याय खलाय च नासूयकाय निर्जवे न चानिर्दिष्टकारिणे इदं प्रियाय पुत्राय शिष्यायानुगताय च रहस्यधर्मं वक्तव्यं नान्यस्मै तु कदाचन। ॐ इति श्रीपरशुरामाष्टाविंशतिनामस्तोत्रं सम्पूर्णम्। श्रीपरशुरामार्पणमस्तु।